सदा सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्दा गोविन्द गोपिकाजीवनस्मरणम् गोविन्दा गो नारायण अखिलगुरो भगवन् नमस्ते दशकनलवत्तारु फार्टि सिक्स् विश्वरूपदर्शनवर्णनम् यि देव पुरा किल त्वयि स्वयमुत्तानशये स्तनन्दये परिजृम्भणतो व्यपावृते वदने विश्वमचष्टवल्लवी पुनरप्यथ बालकैः समम् त्वयि लीला निरते जगत्पते हलसञ्चय वञ्चन क्रुधा तव मृद्भोजनमोचुर भकाः अयिते प्रलयावधौ विभो क्षितितो यादि समस्तभक्षिणः मृदुपाशनतो रुजा भवेत् इति भीता जननी चुकोपसा अयि दुर्विनयात्मकत्वया किमु मृत्सा ब तव सभक्षिता इति मातृगिरम् चिरम् विभो वितथाम् त्वम् प्रतिजज्ञिषे हसन् ते सकलैर्विनिश्चिते विमतिश्चेद्वदनम् विदार्यताम् इति मातृविभर्त्सितो मुखम् विकसत् पद्मनिभम् व्यदारयः अपि मृल्लवदर्शनोत्सुकाम् जननीम् ताम् बहु तर्पयन्निव पृथिवीम् निखिलाम् न केवलम् भुवनान्यप्यखिलान्यदीदृशः कुहचिद्वनमं बुधिः क्वचित् क्वचिदभ्रम् कुहचिद्रसातलम् मनुजादनुजाः क्वचित् सुरा ददृशे किं तदा त्वदानने कलशाम्बुधिशायिनम् पुनः परवैकुण्ठपदादिवासिनम् स्वपुरश्च निजार्भकात्मकम् कतिधा त्वाम् न ददर्शसा मुखे मुखोदरे ननु भूयोऽपि तथा विधाननः अनया स्फुटमीक्षितो भवान् अनवस्थाम् जगताम् बता तनोत् धृततत्त्वधियम् तदा क्षणम् जननीम् ताम् प्रणये न मोहयन् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबालपा किमा नारायण अखिलगुरो ना भगवन् नमस्ते